रेकार्डिंग प्रारब्धं खलु दृश्यते खलु अस्तु वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। स्क्रीन् दृश्यते वा? अस्तु। अद्य वयं कमल पत्रे सन्नन्ताः इत्यस्मिन् विषये किञ्चित् परिचयं प्राप्तुं प्रयत्नं कुर्मः। संस्कृतभाषायाः वैशिष्ट्यं किम् इत्युक्ते प्रकृतिप्रत्यययोजनं। पदम् इति अति मुख्यं भवति संस्कृतभाषायां। तत्र पदस्य निर्माणं कथं भवति इत्युक्ते प्रकृतिप्रत्ययः द्वयोः योजनेन पदं सिद्ध्यति। पदं कतिविधं भवति? कोऽपि वक्तुं शक्नुवन्ति वा? केऽपि? सुबन्तं तिङन्तम् इति पदं द्विविधं भवति संस्कृतभाषायां। सर्वाणि पदानि अस्मिन् सुबन्ततिङन्तयोः एव भागं स्वीकुर्वन्ति। अत्र प्रकृतिः इत्युक्ते किं भवति? धातु अथवा प्रातिपदिकं भवति। उत्तमं, धातुः अथवा प्रातिपदिकम् एतदेव प्रकृतिः इति उच्यते। धातुः अथवा प्रातिपदिकं। प्रकृतिः इत्युक्ते मूलरूपं, पदस्य मूलरूपं यत् भवति तदेव प्रकृतिः इति उच्यते। प्रत्ययाः कीदृशाः? अन्ये कोऽपि वक्तुं शक्नुवन्ति वा? सुधा महोदय। कृत् कृत् प्रत्यय, सन् प्रत्यय, किं सनादि सनादि प्रत्ययः, सनादि तद्धित प्रत्ययः। and अत्र अस्मिन् पदे पठति इत्यत्र किं प्रत्ययः भवति? कः प्रत्ययः? तिङन्तं तिङ् प्रत्ययः अत्र भवति। रामः, उत्तमं। रामः इत्यत्र कः प्रत्ययः? सुबन्तं सुप्रत्ययः। एतादृशं बहवः प्रत्ययाः, अन्ये बहवः प्रत्ययाः अपि सन्ति। स्त्रीप्रत्ययाः, विकरणप्रत्ययाः, सनादिप्रत्ययाः इति बहवः प्रत्ययाः सन्ति। प्रकृतेः सहितं प्रत्ययस्य योजनेन एव पदस्य निर्माणं भवति। इदानीं पठति इत्यत्र कः धातुः, कः प्रत्ययः? 110 कः? प्रशान्त् महोदय। प्रशान्त् महोदय वक्तुं शक्यते वा? पठति इत्यत्र कः प्रत्ययः, कः प्रकृतिः? पट् इति धातुः, ति इति तिङ् प्रत्ययः, द्वयोः योजनेन पठति इति रूपं सिद्ध्यति। अत्र पट् इति मूलधातुः। इदानीं लिखति इति पश्यामः चेत् तत्र लिक् इति धातुः अस्ति मूलरूपं। गच्छति इति पश्यामः चेत् तत्र गम् इति मूलरूपं भवति। इदानीम् अत्र पश्यतु, पिपठिषति, गमयति, असूयति, दासायते, कण्डूयति। अत्र एते सुबन्तं वा तिङन्तं वा? भवन्तः किं चिन्तयन्ति? तिङन्तं। किमर्थम्? अत्र अन्ते ति ते इत्यादि श्रूयते, धातुरूपवत् भासते, अतः तिङन्तम् इति मनसि चिन्ता आगच्छति। किन्तु अत्र पिपठिष्यति इत्यत्र कः धातुः अथवा किं मूलरूपं? पट्
पट् इति वक्तुं शक्यते, किन्तु वस्तुतः पट् इति रूपं नास्ति। वयं धातुपाठे गत्वा पट् इति लिखामः चेत् पठति इति एव रूपं प्राप्नुमः। अष्टाध्यायीं गत्वा पट् इति लिखन्तु, तत्र पिपठिषति इति किं लट् लकारे अथवा कर्तरिप्रयोगे न आगच्छति, सन्नन्तप्रयोगे एव आगच्छति, किन्तु तत्र धातुः भिन्नः अस्ति। तद् वयं किञ्चित् कालानन्तरं पश्यामः। इदानीं गमयति अस्मिन् विषये केऽपि वक्तुम् इच्छन्ति वा? अस्य परिचयः अस्माभिः पूर्वमेव प्राप्तः। निजन्तं निच् प्रत्ययः अत्र अस्ति। अत्रापि गम् इति धातुः इति वक्तुं शक्यते, किन्तु गम् धातोः कर्तरिरूपाणि गच्छति एव। तत्रापि निजन्तस्य निमित्तं तत्र परिवर्तनं भवति, धातोः परिवर्तनं भूत्वा अन्यः धातुः भवति। इदानीम् असूयति, दासायते, कण्डूयति इत्यत्र पश्यामः चेत् दासायते अस्माभिः पठितं परिचयस्तरे। आशायाः ये दासाः ते तस्मिन् सुभाषिते आसीत् दासायते। अत्र बहुकालं चर्चा अपि कृता। अत्र धातुः कः इति। असूयति अत्र धातुः कः। कण्डूयति अत्र कमलस्तरे एव कण्डूयमानेन कटं कदाचित् इति रघुवंशे आगच्छति। अत्र पश्यामः चेत् एते नामधातवः, इत्युक्ते प्रातिपदिकेभ्यः तेषां निर्माणं जातं। तदेव अत्र वैशिष्ट्यं भवति। अस्मिन् विषये अस्मिन् वर्गे किञ्चिदिव वयं परिचयं प्राप्नुमः। किन्तु सर्वेपि धातवः एव, किन्तु तत्र भेदः अस्ति। प्रथमः त्रयः धातवः गणपाठे अस्ति, धातुपाठे क्षम्यतां, गणपाठे नास्ति, धातुपाठे। अष्टाध्याय्याः धातुपाठे तेषाम् आवलिः अस्ति। भूसत्तायां एदवृत्तौ इति धातुपाठे तेषाम् आवलिः अस्ति। किन्तु पिपठिषति, गमयति एते धातुपाठे तेषां निर्माणं नास्ति, किन्तु it is equivalent to the secondary dhatu. It is called as secondary dhatu or derived dhatu. We will come to that later. तदनन्तरम् असूयति, दासायते, कण्डूयति इत्यादयः नामधातवः इति उच्यते। तस्मिन् विषये इदानीं किञ्चिदिव वयं परिचयं प्राप्नुमः। इदानीं धातुः द्विविधं भवति। एकः अस्ति औपदेशिकः, अन्यः आतिदेशिकः। एतत् नूतनं विषयमस्ति, किञ्चित् अवधानेन शृण्वन्तु। औपदेशिकः धातवः इत्युक्ते धातुपाठे येषाम् आवलिः पाणिनिना दत्ता ते औपदेशिकाः इति उच्यते। औपदेशिकः इत्युक्ते उपदेशरीत्या पाणिनिना अथवा महर्षिणा यत् उपदेशरूपेण दत्तं तदेव औपदेशिकः। आतिदेशिकाः इत्युक्ते ऑडियो ब्रेकिंग ओरिजिनल धातवः एते आतिदेशिकः इत्युक्ते श्रूयते वा? we lost you Mahodaya. I couldn't hear. I don't know if it is my अस्तु, अहं पुनः वदामि। धातवः द्विविधाः, औपदेशिकः, आतिदेशिकः। औपदेशिकः इत्युक्ते धातुपाठे येषाम् आवलिः पाणिनिना दत्ता ते औपदेशिकाः। आतिदेशिकः इत्युक्ते प्रत्ययस्य योजनेन नूतन धातोः निर्माणं भवति, तदेव आतिदेशिकः इति उच्यते। अस्मिन् विषये वयं पश्यामः। इदानीम् औपदेशिकाः इत्युक्ते वयं जानीमः धातुपाठे 200 धातवः सन्ति। भूसत्तायां एदवृत्तौ पट् लिक् वन्द् दश ते धातुपाठे तेषाम् आवलिः अस्ति। 10 गणेषु विभाजिताः। भुवादिगणः, जुहोत्यादिगणः इति चुरादिगणपर्यन्तं 10 गणेषु 200 धातवः दत्ताः सन्ति पाणिनिना। तेषां 10 लकाररूपाणि, कृदन्तरूपाणि इति सर्वमपि भवति एव। वयम् एतत् विषयं पूर्वमेव जानीमः। पट् इति एकः धातुः अस्ति, तेन तिङ् प्रत्ययस्य योजनेन पठति इति क्रियापदं सिद्ध्यति। पट् इति धातुः तेन सह कृत् इत्यस्य प्रत्ययस्य योजनेन किं भवति? सुबन्तं भवति। उदाहरणार्थं त प्रत्ययः कृदन्तः, तस्य योजनेन पठितः इति सुबन्तरूपं प्राप्नुमः। तवतु प्रत्ययः, तस्य योजनेन पठितवान् इति रूपं प्राप्नुमः।
एते द्विसहस्रधातवः तेषां भुवादयो धातवः इति सूत्रेण तेषां धातुसंज्ञा भवति। अष्टाध्यायी मध्ये धातुः इत्युक्ते नेम् नाम भवति, संज्ञा इति उच्यते टेक्निकल् रीत्या। तेषां डेफिनेशन् कथं दत्तम् इत्युक्ते पाणिनिना भुवादयो धातवः। भुवादि 10 गणेषु येषाम् आवलिः अस्ति तेषां क्रियायोगे धातुः इति संज्ञा भवति। किमपि क्रियां प्रकटीकर्तुं तेषां नाम किं भवति, धातुः इति संज्ञा भवति। भू भवति, भूसत्तायां भवति इति अर्थे। एदवृद्धौ वृद्धि क्रियां बोधयितुं एदते इति धातुः उपयुज्यते इति अत्र भूवादयो धातवः इति सूत्रम्। अस्य विषयम् अस्मिन् स्तरे न आवश्यकं, किन्तु अवगमनार्थं मया उच्यते। धातुपाठे येषाम् आवलिः उच्यते तेषाम् औपदेशिकाः इति नाम भवति। इदानीम् आदिदेशिकाः इत्युक्ते केचन अन्ये धातवः सन्ति, तेषाम् आवलिः धातुपाठे नास्ति, किन्तु तेषामपि धातुसंज्ञा एव भवति। कथम् इत्युक्ते विशेषप्रत्ययाः सन्ति। सनादिः इति 12 प्रत्ययाः अत्र पश्यन्तु। सनादिप्रत्ययाः इति कृत्प्रत्ययाः सन्ति, तद्धितप्रत्ययाः सन्ति। तादृशं सनादिप्रत्ययाः इति प्रत्ययाः सन्ति, तेषां संख्या 12 प्रत्ययाः सन्ति। के इत्युक्ते सन्, क्यच्, कां, यच्, क्यं, क्यश्, निच्, किप्, क्विप्, यङ्, यक्, आय, इयङ् इत्यादि 12 प्रत्ययाः सन्ति। तेषां ज्ञानम् इदानीं न आवश्यकम्। किन्तु किमर्थम् एतत् उच्यते इत्युक्ते अत्र एव निच् निजन्तः अपि भागं वहति, सन् अपि भागं वहति। अत्र 12 प्रत्ययेषु सन् प्रत्ययः आदिः भवति। सन् इदानीं सर्वादिगणं वयं जानीमः। सर्वादिगणम् इत्युक्ते सर्व, विश्व, उभय, द प्रोनौन्स् इति उच्यते खलु आङ्ग्लभाषया। वयं त्यद्, त्वत्, अहम्, अश्मत्, युष्मत् इत्यादि सर्वेषां नाम किं भवति, सर्वनाम इति संज्ञा भवति। किमर्थम् अत्र सर्वनाम इति नाम प्राप्तम् इत्युक्ते तस्मिन् गणे बहवः शब्दाः सन्ति, तेषाम् आदिः सर्वशब्दः अस्ति। सर्व, आदि, सर्वादि, अतः सर्वादिगणम् इति नाम प्राप्तम्। इदानीं भुवादिगणम् इति चिन्तयन्तु। एतत् कठिनमस्ति चेत् भुवादिगणे प्रथमगणः, तत्र प्रथमः धातुः कः, भूधातुः। अतः तस्य गणस्य नाम एव भुवादिगणः। भू आदिः यस्य सः भुवादिः इति पाणिनिना एतत् विशिष्टं रूपम् अनुसृयते। किम् इत्युक्ते किमपि नाम दातव्यं चेत् प्रथमः शब्दः कः तद् आश्रित्य भुवादिगणः इत्युक्ते भूशब्दः भूधातुः प्रथमः अस्ति इति अर्थः। तादृशमेव नाम अनुसृयते। इदानीम् अत्र पश्यामः चेत् अत्र सनादिप्रत्ययः इति किमर्थं नाम भवति इत्युक्ते अत्र आदिप्रत्ययः किं भवति, सन्। सन् आदिः सनादिः। श्रूयते वा? किमपि स्थगनम् आसीत् चेत् कृपया मां वदतु। अत्र सन् आदिः सनादिः। सनादिप्रत्ययाः 12 प्रत्ययाः सन्ति, तेषु सन् इति आदिः प्रत्ययः अस्ति। अतः एव ते सनाद्यन्ताः इति उच्यन्ते। सनादिप्रत्ययाः यस्य शब्दस्य अन्ते विद्यन्ते ते सनाद्यन्ताः इति नाम प्राप्नुवन्ति। यदि तिङ् अन्ते अस्ति तिङन्तं, सुप् अन्ते अस्ति सुबन्तं, तादृशं सनादिप्रत्ययाः अन्ते अस्ति इत्युक्ते सन्नाद्यन्ताः इति उच्यन्ते। अवगतं? किमपि क्लेशः अस्ति वा? अस्तु। इदानीं सनादिप्रत्ययाः 12 सन्ति इति अस्माभिः पठितम्। अत्र कृत्प्रत्ययस्य योजनेन किं भवति? कृदन्तं भवति। कृदन्तं पदं कीदृशं भवति? सुबन्तं भवति वा प्रातिपदिकं भवति वा? प्रातिपदिकं। तत्र अस्माभिः अवधानेन पठितव्यं। कृदन्तस्य योजनेन केवलं प्रातिपदिकस्य एव निर्माणं भवति, न तु सुबन्तस्य। तादृशम् अत्र सनादिप्रत्ययस्य योजनेन इदानीं तद्धितप्रत्ययाः सन्ति, तेषां योजनेन किं सिद्ध्यति? सुबन्तं पदं सिद्ध्यति, प्रातिपदिकमेव सिद्ध्यति। तद्धितस्य प्रयोजनेन अपि प्रातिपदिकमेव सिद्ध्यति। तदनन्तरं सुप्रत्ययं योजयित्वा वयं सुबन्तं प्राप्नुमः। किमपि प्रत्ययं भवतु,
we get either प्रातिपदिकम् or धातु. कृत् प्रत्ययस्य इदानीम् उदाहरणार्थं पट् इति अस्ति. तत्र त प्रत्ययं योजयामः चेत् किं भवति? त त्यजतु. इदानीं तवतु प्रत्ययं स्वीकरोतु. पट् तवतु किं सिद्ध्यति? पठितवत् इति प्रातिपदिकं सिद्ध्यति. तदनन्तरं वयं सुप्रत्ययं योजयामः, पठितवान् इति रूपं सिद्ध्यति. प्रक्रिया भिन्ना अस्ति. तादृशं तद्धितप्रत्ययेषु अपि तादृशमेव भवति. तद्धितप्रत्ययेषु अपि सुप्रत्ययस्य, इदानीं दशरथस्य अपत्यं पुमान् इति अस्ति चेत् दशरथ, तत्र दशरथ प्लस् किमपि तद्धितप्रत्यय इ वा अण् वा किमपि भवतु, तस्य योजनेन दशरथः इति आसीत् खलु, तत्र सुप्रत्ययस्य लोपः भवति. तदनन्तरं तद्धितप्रत्ययस्य योजनं भूत्वा दाशरथी इति भवति. तदनन्तरं सुप्रत्ययं योजयित्वा एव वयं दाशरथिः इति रूपं प्राप्नुमः. अवगतं वा? इदानीं सन् प्रत्ययाः अस्ति, तेषां योजनेन किं भवति? प्रातिपदिकं भवति वा धातुः भवति वा इति प्रश्नः. किन्तु अत्र किम् उच्यते? सनादिप्रत्ययाः 12 सन्ति. तेषां योजनेन धातोः निर्माणमेव भवति. नूतन धातोः निर्माणं भवति. कृत् प्रत्ययस्य योजनेन प्रातिपदिकं भवति. तद्धितप्रत्ययस्य योजनेन प्रातिपदिकं भवति. सनादिप्रत्ययस्य योजनेन धातुः भवति. अत्र 12 प्रत्ययाः सन्ति. केषाञ्चन योजनं प्रातिपदिकेभ्यः वयं कर्तुं शक्नुमः. वयं पूर्वं दृष्टवन्तः. असूयति, दासायते, कण्डूयति. ये प्रातिपदिकाः सन्ति, प्रातिपदिकेभ्यः वयं सन् प्रत्ययं योजयित्वा एतत् रूपं निर्माणं कृतवन्तः. अवगतं वा? केचन सनादिप्रत्ययान् वयं प्रातिपदिकेभ्यः योजयामः, केचन धातुभ्यः योजयामः. यत्किमपि भवतु, परन्तु अन्तिमं रूपं धातुः एव भवति. वयम् उदाहरणं पश्यामः. इदानीं सन् इति प्रत्ययः अस्ति. One doubt that dasayate, the other 3 example, so those are not pratipadik. You don't get pratipadikam, is it? No, you are not getting pratipadika. You are adding the san pratyaya to a pratipadika. Oh. असूय इति असूयति, असूया अस्ति. असूया इत्युक्ते तद् असूया इति प्रातिपदिकं. तेन सह वयं किमपि सनादिप्रत्ययं योजयामः. तस्मिन् विषये इदानीं न गच्छामः. कः प्रत्ययः, कीदृशं प्रक्रिया इत्यादि विषये अस्माकं ज्ञानं न आवश्यकं. किन्तु प्रातिपदिकेन सह वयं सनादिप्रत्ययं योजयामः चेत् धातोः निर्माणं भवति इति एव विषयः. अस्तु. इदानीम् अत्र उदाहरणं पश्यतु. सन् इति प्रत्ययः इदानीं पूर्वं दृष्टं खलु. सन् क्यच् इति वयं स्वीकुर्मः. इदानीं सन् प्रत्ययः वयं तस्य योजनं धातोः अनन्तरं कुर्मः. इदानीं पट् इति धातु, तदनन्तरं सन् इति प्रत्ययं योजयामः चेत् किं भवति इत्युक्ते पिपटिष इति नूतन धातोः निर्माणं भवति. पट् इति धातुः, तदनन्तरं सन् इति प्रत्ययं योजयामः. तेन किं निर्माणं भवति इत्युक्ते पिपटिष इति पुनः धातुरूपमेव वयं प्राप्नुमः. अवगतं? पट् अनन्तरम् इदानीं कृत् योजयामः चेत् पठितवत् इति प्रातिपदिकं प्राप्नुमः कृत् योजनेन. इदानीं सन् प्रत्ययस्य योजनेन पुनः धातुः एव भवति. पिपटिष इति नूतन आतिदेशिकधातुः भवति. तदनन्तरं वयं पुनः तिङ् प्रत्ययं योजयामः चेत् पिपटिषति इति रूपं सिद्ध्यति. अन्यत् उदाहरणं क्यच्. क्यच् इत्यपि द्वितीयः. अत्र पश्यन्तु, सनादिप्रत्ययेषु क्यच् इति द्वितीयः. क्यच् कुत्र योजयामः चेत् केवलं प्रातिपदिकात् अनन्तरम् एव योजयामः. उदाहरणं पुत्र. पुत्र अनन्तरं क्यच् इति योजयामः चेत् पुत्रीय इति नूतन धातुः भवति. पुत्र क्यच् पुत्रीय. अस्य अर्थः किं? पुत्रम् आत्मनः इच्छति इति अर्थः. पुत्रीयति. तदनन्तरं वयं तिङ् प्रत्ययस्य योजनेन पुत्रीयति इति रूपं सिद्ध्यति. पिपठिषति, पुत्रीयति, एते द्वौ अपि क्रियारूपाणि. किन्तु पिपठिषति इत्यस्य मूलरूपं किं? पिपठिष. पुत्रीयति इत्यत्र पुत्रीय
अत्र पट् इति धातोः अनन्तरं सन् प्रत्ययस्य योजनेन पिपठिष इति धातोः निर्माणम् आसीत्। अत्र पुत्र इत्यस्य प्रातिपदिकात् अनन्तरं क्यच् प्रत्ययस्य योजनेन पुत्रीय इति धातुः एव, पुनः धातुः। सनादिप्रत्ययानां योजनेन धातोः निर्माणमेव भवति, तदेव अवगन्तव्यः अंशः। एकनिमिषम्। अर्थं किं? सॉरी। पुत्रम् आत्मनः इच्छति। पुत्रः इच्छति वा? तस्य कृते पुत्रम् आत्मनः इच्छति। एकनिमिषम्। Sorry, Prashant Mahodaya, you said. वदतु। Was the same question. स्क्रीन् दृश्यते वा? अस्ति खलु? दृश्यते वा? अस्तु। सो अत्र पश्यन्तु, अवगन्तव्यः विषयः किम् इत्युक्ते अस्य कृते मा गच्छन्तु कृपया। सन् क्यच् इत्यादि विषयाणाम् अवगमनार्थम् अथवा किं प्रातिपदिकं वा धातु वा इति विषयं न आवश्यकम्। सनाद्यन्ताः धातवः सर्वे अपि धातुसंज्ञां प्राप्नुवन्ति। स्क्रीन् न दृश्यते। ओ एवं वा? महोदय रामनारायणः अत्र श्रूयते किम्? वदतु महोदय। महोदय अतः सन् प्रत्ययस्य प्रयोजनं यत् इत्युक्ते धातुभ्यः पुनः धातुरूपं सिद्ध्यति तादृशं किल? धातुभ्यः प्रातिपदिकेभ्यः अपि पुनः धातुरूपम्। अत्र पश्यतु, पुत्र दासायते कण्डूयति इति सन् प्रत्ययानां योजनं धातुभ्यः अपि कर्तुं शक्यते, प्रातिपदिकेभ्यः अपि कर्तुं शक्यते, किन्तु अन्तिमं रूपं किं भवति? धातुः एव भवति। तदेव विषयः। तद् अवगन्तं चेत् किमपि चिन्ता नास्ति। कृत् प्रत्ययस्य योजनेन किं भवति? प्रातिपदिकमेव भवति। तद्धितप्रत्ययस्य योजनेन प्रातिपदिकमेव भवति। सनादिप्रत्ययस्य योजनेन धातुः एव भवति। तदेव अवगन्तव्यम्। कृत् प्रत्ययं कुत्र योजयामः? धातोः अनन्तरं। तद्धितप्रत्ययं कुत्र योजयामः? भवती तु सनाद्यन्तप्रत्ययानां विषये वदति किल? केवलं सन् प्रत्ययस्य विषये एव। तस्मिन् विषये अहम् आगच्छामि। इदानीम् अहं सनादिप्रत्ययानां विषये एव तत् पश्यतु, सनाद्यन्तः धातवः इति सनादिप्रत्यये एव अहम् अस्मि। तत्र अग्रिमं स्लैड् पश्यतु। अत्र 12 प्रत्ययाः, तेषां सर्वेषां नाम अस्ति सनादिः। सनादिः अन्ते अस्ति, अतः सनाद्यन्ताः। सनाद्यन्ताः सन्नन्ताः उभयं भिन्नं। सनाद्यन्ताः सन्नन्ता इस् अ सबसेक्ट अंडर सनाद्यन्ता। अवगन्तव्यं तस्मिन् विषये। सनादिधातवः 12, तत्र प्रथमः अस्ति सन्। अवगतं वा? सनादि इति 12 प्रत्ययाः, तेषां योजनेन धातुः भवति। तत्र प्रथमः प्रत्ययः अस्ति सन्। सन् अन्ते अस्ति चेत् सन्नन्तः। इदानीम् अस्मिन् कोविदस्तरे अस्माकं चिन्तनं केवलं सन्नन्तविषये एव अस्ति, न तु सनादिविषये। अत्र भ्रमः मास्तु। सनाद्यन्ताः सन्नन्ताः उभयत्र भेदः कः इति अस्माभिः सम्यक् अवधानेन पठितव्यं। सनादि इत्युक्ते 12 प्रत्ययाः, सन् इत्युक्ते प्रथमः प्रत्ययः अमङ्ग सनादि। इदानीम् अवगतं वा? वयम् इदानीं सन् प्रत्ययस्य अन्ते वयं गच्छामः। इदानीं सन् प्रत्ययः। सन् प्रत्ययः यस्य अन्ते भवति सः सन्नन्तः। सनादिप्रत्ययेषु प्रथमः प्रत्ययः अस्ति सन्। सन् प्रत्ययः अन्ते अस्ति चेत् सन्नन्तः इति तस्य शब्दस्य नाम भवति। जनम् आवश्यकम् इत्युक्ते इच्छार्थकः। महोदय ऑडियो न श्रूयते। इच्छति जिगमिषति, पातुम् इच्छति पिपासति। Instead of like saying patitum ichchati, we can say pipatishati. इच्छार्थं बोधयितुं सन् प्रत्ययस्य उपयोगं भवति। अस्य प्रत्ययस्य
कुत्र योजनं भवति इत्युक्ते केवलं धातुभ्यः एव भवति। सन् प्रत्ययं कुत्र योजयामः? धातोः अनन्तरम् एव तस्य योजनं भवति। अत्र सन् इत्यत्र नकारः लुप्यते, केवलं स इति अवशिष्यते। रूपं पश्यामः चेत् पिपठिषति, पिपासति। अत्र षत्वम् आसीत्, पूर्ववर्णः इकारः अस्ति, अतः षत्वं सत्वं भूत्वा ष इति रूपं प्राप्तं। पिपासति अत्र स इति अवशिष्यते। तस्य अनन्तरं वयं जानीमः कृत् वा शत्रु वा, शत्रु इत्युक्ते किं भवति? अत्, केवलम् अत् अवशिष्यते। अत्र सन् इत्यत्र स इति अवशिष्यते, ष अथवा स इति श्रूयते शब्देषु। अत्र अन्यत् मुख्यं विषयं किम् इत्युक्ते द्वित्वम्। अत्र इदानीं किपठिषति इति स्वीकरोतु। अत्र ष इति सन् प्रत्ययस्य भागः, ति इति तिङ् प्रत्ययस्य भागः। अत्र पिपठि इति किम् इत्युक्ते पट् धातोः द्वित्वम् आसीत्। द्वित्वम् इत्युक्ते द्विवारम् उच्चारणं, द्वित्वं डुप्लिकेशन् इति उच्यते। पट् इत्यस्य द्विवारम् उच्चारणं भवति। अत्र सन् प्रत्ययस्य सन् यङ्गोः इति सूत्रेण द्वित्वं भवति। एतत् अवगतं वा? एतदेव सन्नन्तस्य परिचयः। सन् प्रत्ययः अन्ते अस्ति, अतः सन्नन्तः इति अस्य शब्दस्य नाम। अस्य प्रयोजनं किम् इत्युक्ते इच्छार्थं बोधयति। ते धातुभ्यः एव तेषां योजनं भवति। तत्र स इति श्रूयते, तत्र द्वित्वं भवति। एतावता कुत्र सा भवति, कुत्र सा भवति, कुत्र सा भवति इति भवति पाठयति वा? किं भवति? अस्मिन् स्तरे आम् आम्, तद् आवश्यकं वा? अस्माकं स्तरे न आवश्यकं वा? तद् अहं वक्तुं शक्नोमि, किन्तु इन्कोः इति उच्यते। षत्वस्य नत्वस्य विषये किञ्चित् सूत्रमस्ति खलु, तादृशं षत्वस्य विषये अपि सूत्रमस्ति। इन् को, इन् इत्युक्ते प्रत्याहारे ऐ उन् ऋलुक् एवम् ऐ इति अस्ति खलु। अत्र इन् पूर्ववर्णः इन् अस्ति चेत्, कु अस्ति चेत् षत्वं भवति। अस्मिन् विषये वयम् अन्ते पश्यामः। अद्य समयः अस्ति चेत् वयं पश्यामः, अथवा अग्रिमवासरे अपि वयं द्रष्टुं शक्नुमः। प्रथमं वयं सन्नन्तस्य विषयं ज्ञानं प्राप्नुमः, तदनन्तरं षत्वस्य विषये अपि वयं पठितुं शक्नुमः। इदानीम् अत्र किमपि अन्ये तत्र द्वित्वम् अस्ति, तत्र प्रायः पीपा इति आगच्छति, अतः द्वित्वम् इति वदति वा? आम्, अत्र द्वित्वमेव भवति। द्वित्वं वयं लिट् लकारविषये बभूव इत्यादि वयम् अस्माभिः लिट् लकारे अस्माभिः अधिकं परिचयः न प्राप्तः। लिट् लकारे तत्र द्वित्वं भवति। तादृशं सन् प्रत्ययानां विषये अपि द्वित्वं निश्चयेन भवति। अत्रापि अहं किञ्चिदिव परिचयं वदामि अन्ते। प्रथमं वयं रूपाणि अवगच्छामः, तदनन्तरं षत्वस्य विषये द्वित्वस्य विषये वयम् आगच्छामः। अस्तु वा? इदानीं वयं दृष्टवन्तः इच्छार्थं बोधयितुम् अस्य प्रत्ययस्य योजनं भवति इति। इदानीं पट् इति भवति, पिपठिषति इति रूपं भवति। पट् धातुः परस्मैपदी अस्ति। इदानीं सन् प्रत्ययस्य योजनेन किं भवति इति अस्माकं मनसि भ्रमः भवति। किमर्थम् इत्युक्ते निच् प्रत्ययस्य योजनेन धातुः उभयपदी भवति। सत्यं खलु? पट् इति धातु यदि वयं निच् प्रत्ययं योजयामः तत्र उभयपतिरूपं सिद्ध्यति। तादृशम् अत्रापि भवति वा इत्युक्ते नास्ति। पूर्ववत् सनः इति रूपम् अस्ति। किम् इत्युक्ते पूर्वं धातुपाठे धातुः कीदृशः आसीत्? परस्मैपदी आसीत् वा आत्मनेपदी आसीत् वा? तादृशमेव सन् प्रत्ययस्य योजनेन अपि भवति। पूर्ववत् सनः, पट् धातुः परस्मैपदी आसीत्, अतः पट् धातोः सन् प्रत्ययरूपमपि परस्मैपदिः एव भवति। पिपठिषति इति एव भवति, पिपठिषते इति न भवति। वन्द् धातुः आत्मनेपदिः अस्ति, अतः पूर्ववत् सनः। विवन्दिषते इति आत्मनेपदिरूपमेव भवति। अत्र क्लेशः नास्ति खलु? पूर्ववत् सनः इति पूर्वं परस्मैपदी आसीत् चेत् इदानीमपि परस्मैपदी, पूर्वम् आत्मनेपदी आसीत् चेत् इदानीमपि आत्मनेपदी, सन् प्रत्ययस्य योजनानन्तरमपि। किन्तु अत्र अपवादाः सन्ति। किम् इत्युक्ते ज्ञा, श्रृ, स्मृ, दृश् एते चत्वारि धातवः, तेषाम् आत्मनेपदिरूपमेव भवति। जिज्ञासते, शुश्रूषते,
सुष्मूर्षते इति चिन्तयामि। अहं स्मृधातोः रूपं सम्यक् न जानामि, इदानीं स्मरणे नास्ति। दृदृक्षते दिदृक्षते इति रूपं, तादृशं सर्वेषामपि आत्मनेपदिरूपमेव भवति, एतेषां चत्वारिणाम् एव। सामान्यतः पूर्वं यद् आसीत् तदेव भवति, अपवादविषये आत्मनेपदी चत्वारः धातवः तेषाम् आत्मनेपदिरूपमेव भवति इति अस्य विषयः। इदानीं वयं पट् धातोः अनन्तरं वयं जानीमः दशलकारेषु रूपाणि भवन्ति। पठति, पठतः, पठन्ति, पठतु, अपठत् इत्यादि दशलकारेषु रूपाणि भवन्ति। कृदन्तरूपाणि अपि तवतु, अणियर्, त प्रत्यय, त्वा, तुमुन्, ल्यप्, शत्रु, शानच् इत्यादि सर्वाणि रूपाणि, लकाररूपाणि, कृदन्तरूपाणि उभयम् अपि सामान्यतः पट् धातोः अनन्तरं भवति। अत्रापि सन् प्रत्ययानां योजनानन्तरम् अपि तादृशं भवति वा इति प्रश्नः। आम्, तादृशं भवति। दशलकारेषु रूपाणि भवति। लट् लकारे पिपठिषति, पिपठिषतः, पिपठिषन्ति इति रूपं भवति। पिपठिषतु इति लोट् लकारे, अपिपठिषत् इति लङ् लकारे। एतादृशं सन् प्रत्ययस्य योजनानन्तरमपि दशसु लकारेषु रूपाणि भवन्ति। तादृशं कृत् प्रत्ययानां योजनेन अपि सर्वेषां रूपसिद्धिः भवति एव। उदाहरणार्थं पिपठिषा, पिपठिषुः। पिपठिषति इत्युक्ते कः अर्थः? पठितुम् इच्छति। बालकः पिपठिषति, बालकः पठितुम् इच्छति। पिपठिषा, बालकस्य पिपठिषा आसीत्। वयं पिपासा, काकस्य पिपासा आसीत् इति वयं पूर्वमेव आरम्भस्तरे एव पठितवन्तः। पिपासा इत्युक्ते किं? पातुम् इच्छा, इच्छां बोधयितुम् एकं प्रत्ययमस्ति, तदेव पिपठिषा, पिपासा। अन्यत् एकं रूपमस्ति पिपठिषुः। बालकः पिपठिषुः अस्ति इत्युक्ते विशेषणरूपेण बालकः पठितुम् इच्छुः अस्ति। बालकस्य कृते विशेषणरूपेण पिपठिषुः इति रूपं भवति। बहवः सन्नन्तरूपाणि सन्ति, किन्तु कोविदस्तरे वयं पिपठिषति, पिपठिषा, पिपठिषुः इति त्रीन् रूपान् एव वयम् इदानीं कोविदस्तरे पश्यामः। पिपठिषा, पिपठिषु किं भेदम् अस्ति? पिपठिषा इत्युक्ते इच्छा, इच्छां बोधयति, पठितुम् इच्छा। पिपासा, पिपासा इत्युक्ते किम्? इदानीं तद् अस्माकं मनसि सम्यक् अस्ति, रूढ्या अस्ति। पिपासा इत्युक्ते किं? पातुम् इच्छा। पठितुम् इच्छति क्रिया अत्र अस्ति, अत्र पठितुम् इच्छा अस्ति। बालके पिपठिषा अस्ति, किन्तु पिपठिषुः इत्युक्ते विशेषणरूपेण बालकः विशेषणरूपेण गतवान् इत्युक्ते गतवान् इति बालकः गतवान् इत्युक्ते विशेषणमस्ति खलु, तादृशं पिपठिषुः, बालकः पिपठिषुः अस्ति इति विशेषण। अत्र भावं पिपठिषा इत्यत्र पठनस्य भावं मुख्यं भवति। पिपठिषुः इत्यत्र कर्तुः प्राधान्यं भवति। पिपठिषा त प्रत्ययं वा? न, अत्र अन्यत् प्रत्ययः अस्ति, अत्र त प्रत्ययः नास्ति। पिपठिषुः तदपि त प्रत्ययः न, एतत् द्वयमपि इदानीमेव अस्माभिः नूतनरीत्या पठ्यते। एते वयं कृत् प्रत्ययेषु वयं पूर्वं न पठितवन्तः। एते नूतनप्रत्ययाः, तेषां योजनं सन् प्रत्ययेषु अनन्तरमेव भवति। अहं प्रदर्शयामि इदानीं। महोदय, भवती इतः पूर्वं श्रूयते किं? महोदय, इतः पूर्वं भवती किञ्चित् निच् प्रत्ययस्य रूपं रूपविषये भवती उक्तवती किल? मम प्रश्नः तत्र श्रवणार्थं भवती अवदति किल? पठति इति अस्ति, इत्युक्ते तस्य निच् प्रत्ययस्य योजनेन पाठयति अपि इति भवति, पाठयते अपि भवति वा? आम् आम् भवति। इदानीम् अहं प्रदर्शयामि, अत्र पश्यन्तु। धातुपाठे पट् इति अहं पट् व्यक्तायां वाचि इति रूपं स्वीकुर्मः। इदानीं प्रथमं वयं कर्तरीरूपं पश्यामः। पठति, पठतः, पठन्ति, पठसि। वयं जानीमः दशसु लकारेषु रूपाणि भवन्ति। कृदन्तरूपाणि अपि अस्माकं
परिचयः पूर्वमेव सम्यक् प्राप्तम्। इदानीं अत्र पश्यन्तु निजन्ते निजन्ते पश्यामः चेत् अत्र पश्यन्तु आतिदेशिकः धातुः पाठी। अत्र पट् इति धातुः नास्ति, पाठी निच् प्रत्ययस्य योजनेन पट् बिकम्स् पाठी। निच् अपि सन्नन्तप्रत्ययः सनादिप्रत्ययः, सन्नन्त नास्ति, सनादिप्रत्ययेषु एकः अस्ति निच्। तस्य योजनेन किं भवति, पट् धातुः पाठी भवति, पट् बिकम्स् पाठी। दिस् इस् अ डिरैव्ड् धातु, अवगतं वा? तस्य रूपाणि पश्यन्तु, पाठयति इति अपि भवति, पाठयते। सर्वे निजन्ताः उभयपदिनः इत्युक्ते पूर्वं परस्मैपदी आसीत् चेदपि उभयपदी भवति निजन्तस्य अनन्तरं। स्पष्टं खलु? इदानीम् अत्र सन्नन्ते पश्यन्तु, सन्नन्ते पश्यामः चेत् पूर्ववत्, पूर्वं पट् इति परस्मैपदी आसीत्, ततः पिपठिषति, पिपठिषतः, पिपठिषन्ति इति। अत्रापि पश्यन्तु आतिदेशिकधातुः पिपठिष, पट् तदनन्तरं सन्, तस्य योजनेन किं भवति, पिपठिष इति नूतन धातुः, पुनः धातुः एव आसीत् पिपठिष। अवगतं वा? अत्र दशसु लकारेषु रूपाणि भवन्ति सर्वेपि। सन्नन्ते कर्तरि लुङ्, कर्तरि आशीर्लिङ्, अस्य कर्मणि रूपाणि अपि सन्ति। इदानीं वयं केवलं सन् अस्माकं कोविदस्तरे किं भवति, पिपठिषति इत्यस्य रूपं वयं प्राप्नुमः। तदनन्तरं कृदन्तस्य कृते, अतः पुनः गच्छन्तु, सनी कृदन्ते इति अस्ति। तत्र गच्छामः चेत् तत्रापि सर्वेषां कृत्प्रत्ययानां योजनं भवति। कुत्र, पिपठिष इति अनन्तरं वयं पुनः ल्युट् प्रत्ययं योजयामः चेत् पिपठिषण इति भवति। पश्यन्तु, त प्रत्ययं योजयामः चेत् पिपठिषत्, पिपठिषीत, पिपठिषितवत् इति। शत्रुशानच् इति सर्वेषामपि रूपाणि भवति। त्वा, तुमुन्, घै इति सर्वं भवति। अन्ते वयम् आगच्छामः चेत् उ इति एकः प्रत्ययः, तद् कृत् प्रत्ययः, तस्य योजनेन किं भवति, पिपठिषु, पिपठिष इति धातु, तदनन्तरम् उ इति प्रत्ययं योजयामः चेत् पिपठिषु, तादृशं पिपठिष इति धातु, तदनन्तरम् अ इति कृत् प्रत्ययं योजयामः चेत् पिपठिषा इति रूपं सिद्ध्यति। अत्र किमपि क्लेशः अस्ति वा? आरम्भस्तरे किञ्चित् अधिकम् इव भासते, किन्तु कृपया पुनः पुनः गच्छन्तु, पुनः पुनः पठन्तु, निश्चयम् उपयोगं भवति। किमपि प्रश्नः अस्ति चेत् पृच्छन्तु। अत्र धातुपाठं गत्वा पुनः सावधानेन सर्वं पश्यन्तु। धातुरूपं किं, निजन्तरूपं किं, तदनन्तरं नार्मल् कृदन्तरूपं किं, सनी कृदन्तरूपं, सर्वेषामपि अत्र आवलिः अस्ति। अत्र पश्यन्तु, कृदन्ते रूपाणि सन्ति। अत्र पठितवान्, पठितवत्, पठनीयं, पठितव्यम् इत्यादि सर्वेषां रूपाणि भवन्ति। सनी, सन् प्रत्ययस्य योजनानन्तरमपि कृदन्तानां भवति, निच् प्रत्ययस्य योजनानामपि सर्वेषामपि आवलिः अत्र धातुपाठे अस्ति। सर्वं न आवश्यकम्। इदानीं सावधानेन एकवारं गच्छन्तु, पुनः प्रश्नाः सन्ति चेत् अग्रिमवासरे पृच्छन्तु। इदानीम् अस्माकम् अवधानं कुत्र भवितव्यम् इत्युक्ते, त्रिषु रूपेषु, पिपठिषति इति लट्लकाररूपे, पिपठिषा, पिपठिषुः इति कृदन्तरूपे। अवगतं वा? पिपठिषति इत्युक्ते पठितुम् इच्छति, पिपठिषति इत्युक्ते पठितुम् इच्छति, बालकः पिपठिषति, पिपठिषा इत्युक्ते भावं, पठितुम् इच्छा, पिपठिषुः पठितुम् इच्छुः, यः पठितुम् इच्छति सः पिपठिषुः अस्ति। वयम् एतत् ज्ञानं विना एव तेषां प्रयोगं कुर्वन्तः स्मः। वयम् अग्रे उदाहरणं वदामि। अत्र पश्यन्तु, पट् योजनेन पठति, तिङ् योजनेन पठति, पट् कृत्प्रत्ययस्य योजनेन पठितः, पठितवान्, पठितवत्, पठितव्यं, पठनीयम् इत्यादि बहवः कृदन्तरूपाणि भवन्ति। तादृशमेव धातोः अनन्तरं सन् प्रत्ययस्य योजनेन सन्नन्तः धातुः भवति। पठ्, तदनन्तरं सन् प्रत्ययस्य योजनेन किं भवति, पाठी इति नूतन धातुः। एतत् विषयं मनसि सम्यक् अवगन्तव्यम्। सन् प्रत्ययस्य योजनानन्तरं पुनः धातुः एव भवति, तदेव आदिदेशिकः, सेकेण्डरी आर् डिरैव्ड् इति उच्यते।
तदनन्तरं तस्य कृते तिङ् प्रत्ययस्य योजनेन तिङन्तं भवति। अत्र पश्यन्तु, पट् इति धातुः अत्र घनपाठे अस्य आवलिः अस्ति। घनपाठे अस्ति, वयं क्षम्यतां पुनः पुनः अहं घनम् इति वदामि। धातुपाठे अस्य आवलिः अस्ति। पट् इत्यस्य पट् व्यक्तायां वाचि इति पाणिनिना धातुपाठे अस्य आवलिः दत्ता अस्ति। एषः औपदेशिकः इत्युक्ते उपदेशरूपेण पाणिनिना दत्तम्, अतः औपदेशिकः धातुः। तदनन्तरं सन् प्रत्ययं योजयामः। इदानीं किं भवति? पिपटिष इति नूतन धातुः भवति। एषः धातुः धातुपाठे अस्ति वा? नास्ति। अतः अस्य कः नाम? आतिदेशिकः धातुः, डिरैव्ड धातु इति अर्थः। Equivalent, if you want to understand it, like it's like an equivalent, it's equivalent to a derived dhatu. Dhatu derived from another dhatu. Ichartam bodhayitum dhatoho anantaram sanpratyasya yojanena punaha dhatoho nirmanam bhavati. Atra sa becomes sha because of shatvam and pat becomes pipati because of dvitvam. Idanim kimapi prashnah asti va asya krute? कथं निर्माणम् आसीत्? कथं एकवारं पाठी इति भूत्वा तदनन्तरं तस्मात् कृदन्तरूपाः सञ्जायते वा? आम्, किं पुनः एकवारं वदतु महोदय, मया न श्रुतम्। क्षम्यताम्, एकवारं पाठी इति परिवर्तनं सन् प्रत्ययस्य योजनेन पाठी इति भूत्वा तदनन्तरं तस्मात् कृदन्तरूपाणि आगच्छन्ति वा? पिपठिष्यति, पिपठिषुः इति, पिपठिषुः, पिपठिषा इति। पाठी इति निजन्तरूपम्। अत्र पश्यन्तु, पाठी इति निजन्ते एव निच् प्रत्ययस्य योजनेन पाठी भवति, किन्तु सन् प्रत्ययस्य योजनेन किं भवति? पिपठिष इति भवति। सत्यं, भवता उक्तं सम्यक् एव। क्षम्यतां, तावदेव। अस्तु, पिपठिष इति भवति। पिपठिष इति कीदृशं? तद् धातुः अस्ति खलु। धातोः अनन्तरम् अस्माभिः लकाररूपाणि अपि कर्तुं शक्यते, कृदन्तरूपाणि अपि कर्तुं शक्यते। वयं पूर्वमेव अतः एव कृदन्तानां वयं शत्रु, शानच्, तवतु, तुमुन् सर्वमपि पूर्वमेव पठितवन्तः। तेषां निर्माणं यदा धातुतः भवति तादृशं पिपठिष इति धातोः अनन्तरमपि कृदन्तरूपाणि अपि कर्तुं शक्यते, लकाररूपाणि अपि कर्तुं शक्यते। अवगतं वा? धातुः इति उक्तं, धातोः किं किं प्रापर्टीस् अस्ति तत् सर्वमपि कर्तुं शक्यते। धातोः अनन्तरं विल् गेट् lakara rupas as well as kridanta rupas. So Pipatisha will eventually get all the lakara rupas as well as the kridanta rupas. Even Nich will get all the kridanta rupas and the lakara rupas, because that is also a sanadi dhatuhu. Spashtam va? Idanim atra pashyantu Pipatisha iti nutana dhatuhu tena ting pratyasya yojanena Pipatishati, Pipatishatu, Apipatishat iti dashashu lakareshu rupani bhavati. Tena saha punaha krit pratyasya yojanena atra a iti pratyayah tasya yojanena Pipatisha iti rupam siddhyati. Pipatisha itukte patitum icha, pipasa, patum icha. Etat sarvada strilinge eva asti. अप्रत्ययस्य योजनेन स्त्रीलिंग रूपम् एव संभवति. पिपटिषा, पिपासा एतादृशं रूपाणि भवन्ति. तदनन्तरम् अन्यः कृत् प्रत्ययः अस्ति उ इति प्रत्ययः. तस्य योजनेन पिपटिषुः इति रूपं भवति. अत्र किं पश्यामः चेत् पठितुम् इच्छुः, यः बालकः पठितुम् इच्छति तस्मिन् विशेषणरूपेण, बालकस्य विशेषणरूपेण पिपटिषुः इति रूपं सिद्ध्यति. अत्र त्रिषु लिङ्गेषु अपि रूपाणि सम्भवन्ति. अत्र अवधानेन पश्यन्तु. पिपटिषति इत्यत्र लट् लकारः, पिपटिषति, पिपटिषतः, पिपटिषन्ति तादृशं त्रिषु पुरुषेषु त्रिषु वचनेषु अपि रूपाणि भवन्ति. पिपटिषा, पिपटिषुः इत्यत्र कृदन्तरूपम् अस्ति, अतः सुबन्धं भवति. किं विभक्ति, सर्वासु विभक्तिषु वचनेषु लिङ्गेषु अपि रूपाणि भवन्ति. अत्र पुनः एकवारं प्रदर्शयामि. अत्र पश्यन्तु.
अत्र पिपटिष इति नूतनधातुः तदनन्तरं पिपटिषति पिपटिषतः पिपटिषन्ति पिपटिषसि पिपटिषथः पिपटिषथ पिपटिषामि पिपटिषावः पिपटिषामः इति लट्लकारे रूपं कर्तरि तादृशं सर्वत्र अपि लुट् लट् लिङ् लुङ् सर्वत्र भवति किन्तु कोविदस्तरे अस्माकं ज्ञानं लट्लकारस्य कृते एव भवति अत्र क्लेशः नास्ति इदानीं कृदन्तस्य विषये गच्छन्तु एकनिमिषम् सनीकृदन्ते इति गच्छामः चेत् अत्र अन्ते सर्वं त्यजन्तु अन्ते आगच्छन्तु ऊ प्रत्ययस्य योजनेन किं भवति पिपटिषु ऊ पिपटिषु तत्र त्रिषु लिङ्गेषु रूपाणि भवन्ति पुल्लिङ्गे पिपटिषुः स्त्रीलिङ्गे पिपटिषुः नपुंसकलिङ्गे पिपटिषु अत्र नुदामः चेत् विभक्ति सर्वासु विभक्तिषु वचनेषु रूपाणि भवन्ति बालकः पिपटिषुः अस्ति बालकौ पिपटिषु भवतः गुरुः गुरुगुरवः तादृशं रूपाणि भवन्ति तादृशं स्त्रीलिङ्गे अपि रूपाणि भवन्ति अवगतं वा इदानीं वक्तव्यं चेत् बालकः पिपटिषति इत्युक्ते बालकः पठितुम् इच्छति इदानीं पिपटिषुं बालकम् अनुवदतु इत्युक्ते यः बालः पठितुम् इच्छति तादृशं बालकं किं वदति तद् अनुवदतु इति यदि वयं तवतु शत्रु शानच् इत्यादिषु वयं सर्वासु विभक्तिषु वचनेषु वयं रूप वाक्यस्य निर्माणं कृतवन्तः तादृशम् अत्रापि कर्तुं शक्यते पिपटिषोः बालकस्य इति सर्वासु विभक्तिषु किं विशेषणरूपेण वयं वचन वाक्यनिर्माणं कर्तुं शक्नुमः इदानीम् अत्र पिपटिषा इति अत्र नित्यस्त्रीलिङ्गशब्दः पिपटिषा स्त्रीलिङ्गे एव रूपं भवति पिपटिषा इति एकनिमिषम् अत्र रूपं सर्वासु विभक्तिषु वचनेषु भवति बालकः पिपटिषया भगवद्गीतां पठति पठितुम् इच्छया इति अर्थः भवति पिपटिषा इत्युक्ते पठितुम् इच्छा पठितुम् इच्छया पठितुम् इच्छायाः पठितुम् इच्छायाम् इति सर्वत्र अपि वयं रूपं प्राप्तुं शक्नुमः महोदय बालकः पिपटिषया इति भवति वा तद् विशेषणं नास्ति वा अत्र एव विशेषणं पिपटिषुः इत्यत्र एव विशेषणम् अत्र पिपटिषा इत्युक्ते भावमेव प्रकटयति बालकः पिपासया गच्छति इत्युक्ते he was roaming due to thirst अस्तु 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 अत्र भेदः अस्ति अत्र पिपटिषुः इत्येव विशेषणरूपेण प्रयुज्यते पिपटिषा इति भावं ल्युडन्तम् अस्ति खलु पठनं गमनं तादृशं पिपटिषा इति भावं प्रकटयति किन्तु स्त्रीलिङ्गे अस्ति अस्तु किञ्चित् बहवः विषयाः एकस्मिन् पुनः प्रश्नः वदतु महोदय क्षम्यतां महोदय पिपटिषुः पुनः स्त्रीलिङ्गे अपि पिपटिषुः एव इत्युक्ते पुल्लिङ्ग स्त्रीलिङ्ग मध्ये भेदः नास्ति वा साधारणतया किञ्चित् उकारान्त इदानीं धेनुः रूपवत् भवति अत्र गुरुः अत्र धेनुः वत् भवति लघु भेदः भवति पिपटिष एक्स्ट्रा रूपाणि भवन्ति अत्र पश्यन्तु सावधानेन पश्यन्तु पिपटिषुः इति स्त्रीलिङ्गे पिपटिषुः पिपटिषु तादृशम् अत्र पश्यन्तु पिपटिष्वै धेन्वै तादृशम् अत्र धेनुशब्दवत् भवति अत्र गुरुशब्दवत् भवति अत्र लघु लघु इति शब्दवत् त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति अप्रत्यय भावं बोधयति ऊ प्रत्ययः कर्तृत्वं बोधयति कर्ता कर्तोः विशेषणं कर्तुः विशेषणरूपेण प्रयुज्यते लैक् तवतु तादृशं दिस् ऊ प्रत्यय बिहेव्स लैक् दट् तवतु लैक् विशेषणरूपेण भवति पठितुम् इच्छति पिपटिषति पठितुम् इच्छा पिपटिषा पठितुम् इच्छुः पिपटिषुः इति रूपाणि त्रिषु रूपाणि अस्मिन् स्तरे अस्माभिः अवधानम् अत्र एव दातव्यं त्रिषु रूपेषु तेषां पुरुष वचन विभक्ति लिङ्ग विषये अस्माकम् अवधानं दातव्यम्
अत्र लघु सुलभरीत्या अवगन्तव्यं चेत् इच्छा आकारः अस्ति, इत्रापि आकारः अस्ति। इच्छुः उकारः, अत्रापि उकारः इति किमपि however you think you can remind that, you can make yourself comfortable with that. इदानीं पश्यन्तु पिपासा। पिपासा अस्माभिः पूर्वमेव पठितं। पिपासा इत्युक्ते पातुम् इच्छा। काकस्य पिपासा आसीत्। काकः पातुं काकस्य कृते पातुम् इच्छा आसीत्। मुमुक्षुः, मुमुक्षुः वयं जानीमः, वयं सर्वे पूर्वमेव श्रुतवन्तः। मुमुक्तुम् इच्छा, मुमुक्षुः इत्युक्ते कः अर्थः? यः मोक्तुम् इच्छति, यस्मिन् मोक्तुम् इच्छा, यः मोक्तुम् इच्छुः अस्ति तस्य मुमुक्षुः इति व्यवहारः। वयं भगवद्गीतायाः प्रथमं श्लोकं जानीमः, धर्मक्षेत्रे कुरुक्षेत्रे समवेदा युत्सवः। तदपि पठितुम् इच्छुः, योद्धुम् इच्छवः। योद्धुम् इच्छुः युत्सुः गुरुशब्दवत्, गुरुः गुरु गुरवः, युत्सुः युत्सु युत्सवः इति अस्माभिः पूर्वम् अस्य ज्ञानं प्राप्तं, किन्तु एतत् सनादि सन्नन्तः इति अवधानं विना पूर्वमेव अस्माभिः प्राप्तम्। सो अत्र त्रिषु विषयं पठितुम् इच्छति, पठितुम् इच्छा, पठितुम् इच्छुः। अस्य किमपि प्रश्नः अस्ति चेत् पृच्छन्तु। वयं किञ्चित् अभ्यासं कुर्मः चेत् मनसि तिष्ठति। समयः अस्ति, वयं किञ्चित् कुर्मः। तत्र केवलम् अवगमनार्थं पिपासा इति पदमस्ति अथवा पिपठिषा इति अस्ति चेत् प्रायः तद्धितार्थे वयं पठामः किल, सुन्दरता तादृशं किल, तत् केवलं सुन्दरता तादृशं, किन्तु तद्वत् नास्ति। अत्र भिन्नः प्रत्ययः, अत्र भिन्नः प्रत्ययः। तदवगतम्। इदानीं पश्यन्तु, तुमुन् प्रत्ययस्य किं प्रयोजनमस्ति तदेव सन्नन्तस्यापि प्रयोजनमस्ति। पठितुम् इच्छति, वयं पठितुम् इच्छति इति पदद्वयम् उपयुज्य वदामः, तदेव अर्थं पिपठिषति इत्यस्मिन् इति अनेनापि वयं वक्तुं शक्यते। भाषायां बहुविध प्रकारेषु वयम् एकमेव विषयं वयं वक्तुं शक्नुमः। तादृशः what to say, that sort of privilege is available in Sanskritam. That is the beauty of Sanskritam. Patitum ichchati iti tumun pratyasya yojanam bhavati. Tadrisha artheshu eva pipatishati iti vayam kartum shaknumah. Tadeva uchyate icchartakah dhatuh. San pratyayah icchartakah iti uchyate. So Mahodaya, for all the dhatus, it is in the icchartaka, is it? Even for dhatus like bhu dhatu? आम्, सर्वत्र सर्वेभ्यः धातुभ्यः वयं सन् प्रत्ययस्य योजनं कर्तुं शक्नुमः। लकाररूपाणि कृदन्तरूपाणि अपि वयं प्राप्तुं शक्नुमः। Only इच्छार्थकः वा? आम्, इच्छार्थकः। सन् इस् ओन्ली फॉर इच्छार्थकः। We saw the rest of the dhatus, right? सनादि प्रत्ययेषु बहवः सन्ति, 12 प्रत्ययाः सन्ति, प्रत्येकस्यापि भिन्न भिन्न अर्थाः सन्ति। अस्तु। प्रत्येकस्य योजनेन भिन्न भिन्न अर्थेषु वयं रूपाणि प्राप्तुं शक्नुमः। अस्तु। इदानीं वयं किञ्चित् पश्यामः। राजश्री महोदय, भवती वदतु। पट् धातुः, तस्य लकाररूपं किं? पठति। तस्य सन्नन्ते लट् लकाररूपं किं? पिपठिषति। कृदन्ते अप्रत्ययस्य योजनेन पिपठिषा, पिपठिषुः। अत्र वाक्यं, विग्रहवाक्यं वदतु। पिपठिषति इत्युक्ते पठितुम् इच्छति, पिपठिषति। पठितुम् इच्छा, पिपठिषा। पठितुम् इच्छुः, पिपठिषुः। उत्तमम्। इदानीं सुधा महोदय, भवती वदतु। गम्। गम् गच्छति, जि गमिष्यति, जि गमिषा, जि गमिषुः। जि गमिष्यति गच्छन् इच्छति, गन्तुम् इच्छति, गन्तुम् इच्छति, गन्तुम् इच्छति, गन्तुम् इच्छति, गन्तुम् इच्छति, जिगमिषति, गन्तुम् इच्छति, जिगमिषति, गन्तुम् इच्छा, जिगमिषा,
गन्तुम् इच्छुः जी गमिषुः। उत्तमम्। इदानीं प्रशान्त् महोदय रक्ष रक्षति रिरक्षिषति रिरक्षिषा रिरक्षिषुः। उत्तमम्। इदानीं वाक्यं रक्षति इच्छति रक्षितुम् इच्छति रक्षितुं रक्षितुम् इच्छति रक्षितुम् इच्छा। पुनः एकवारं वदतु महोदय। रक्षितुम् इच्छति रिरक्षिषति टङ् ट्विस्टर् अस्ति। पुनः पुनः अभ्यासं कुर्वन्तु कृपया, अतः तदा एव मनसि सम्यक् भवति। रक्षितुम् इच्छति रिरक्षिषति रक्षितुम् इच्छा रिरक्षिषाः रक्षितुम् इच्छु रिरक्षिषुः। उत्तमं। राम महोदय धाव धातुः धावति धावति इति लकारः दिधाविशति इति सन्नन्तः लट् लकारे दिधाविशति। अनन्तरं अप्रत्ययस्य योजनेन दिधाविषा दिधाविषा। अनन्तरम् उप्रत्ययस्य योजनेन दिधाविषुः दिधाविषुः। अतः दिधाविशति इत्युक्ते धावितुम् इच्छति। उत्तमम्। दिधाविषा धावितुम् इच्छा। श्रूयते वा? धावितुम् इच्छा धावितुम् इच्छति दिधाविशति धावितुम् धावितुम् इच्छा दिधाविषा धावितुम् इच्छुः दिधाविषुः। उत्तमम्। अहम् एतत् अहं व्योमसंस्कृतपाठशालातः भवन्तः एव अपि प्राप्तुं शक्नुवन्तः। अहं शेर् करोमि। ततः अतिगाः किञ्चित् अहम् अडिशन् कृतवती। अहम् एतत् शेर् करोमि। कृपया अभ्यासं कुर्वन्तु। बिकास् एतत् बहु नूतनम् अस्ति। रूपाणि अपि बहु नूतनानि सन्ति। वयं द्वित्वस्य विषये किञ्चित् परिचयं प्राप्नुमः, किन्तु बहुवारं पुनः पुनः पठन्तु, तदा एव मनसि सम्यक् तिष्ठति। वयम् अग्रिमसप्ताहे अपि पुनः अभ्यासं कुर्मः। भवन्तः अपि गृहे कुर्वन्तु। इदानीम् अस्माभिः किं पठितं तस्मिन् विषये अहम् इदानीं किञ्चित् इव वदामि। एतत् चित्रं दृश्यते वा? आम्। अत्र इदानीं पूर्णं न पश्यन्तु। इदानीम् अत्र पश्यन्तु। एतत् भागं प्रातिपदिकं सुप्रत्ययः सुबन्तम् एतत् प्रथमं पश्यन्तु। अत्र प्रातिपदिकम् इति मूलं भवति। प्रातिपदिकात् अनन्तरं वयं सुप्रत्ययं योजयामः। सुप् सुऔजस् इत्यादि प्रत्ययाः सन्ति। तेषां योजनेन सुबन्तरूपाणि सिद्ध्यन्ति अथवा नामपदम् इति उच्यते। उदाहरणार्थं राम। तदनन्तरं सुप् योजयामः चेत् रामः इति रूपं सिद्ध्यति। राम इति प्रातिपदिकं, रामः इति पदं, प्रथमा एकवचनं। रामौ रामेषु इत्यादि सप्तसु विभक्तिषु वचनेषु रूपाणि भवन्ति। वयं तद् जानीमः। इदानीम् एतत् त्यजन्तु, अत्र आगच्छन्तु। अत्र धातुः अस्ति। धातोः अनन्तरं तिङ् प्रत्ययं योजयामः। तिप्तश्चि इत्यादि प्रत्ययाः सन्ति। तेषां योजनेन किं भवति? तिङन्तम् अथवा क्रियापदम् इत्यस्य रूपं भवति। उदाहरणं पट्। तदनन्तरं तिङ् योजयामः चेत् पठति इति पदं। पट् इति धातुः, पठति इति पदं, तिङन्तम्। एतत् द्वयमेव प्रातिपदिकम् अथवा धातुः, एते एव मूलविषयाः। प्रकृतिः इति उच्यते। संस्कृतभाषायां तु प्रकृतिः इत्युक्ते either it should be प्रातिपदिकम् अथवा धातुः। प्रातिपदिकात् अनन्तरं सुप्रत्ययं योजयामः चेत् सुबन्तं भवति। धातोः अनन्तरं तिङ् प्रत्ययं योजयामः चेत् तिङन्तं भवति। एतावता स्पष्टं खलु? एतत् अस्माभिः पूर्वमेव ज्ञातम्। इदानीं पश्यतु, धातोः अनन्तरं कृत् प्रत्ययं योजयामः। उदाहरणं त्वा, तुमुन्, ल्यप्, शत्रु, शानच्, त, तवतु, तव्य, तनीयर् इति बहवः, ल्युट्, घै इति बहवः कृत् प्रत्ययाः सन्ति। ते कुत्र युज्यन्ते इत्युक्ते धातोः अनन्तरम् एव।
धातुः कृत् प्रत्ययः तस्य योजनेन किं भवति प्रातिपदिकं भवति धातु straight away does not become subanta because of कृत् it becomes प्रातिपदिकम् अवगतम् अत्र अस्मिन् विषये अवधानेन पश्यन्तु धातोः अनन्तरं कृत् प्रत्ययस्य योजनेन केवलं प्रातिपदिकं भवति उदाहरणं पट् तवतु पठितवत् इति रूपं भवति तदनन्तरं पुनः वयं सुप्रत्ययं योजयामः पठितवान् दिस् इस् अ प्रक्रिया धातुः कृत् प्रत्ययः प्रातिपदिकं पुनः सुप्रत्ययः सुबन्तम् इति भवति तादृशमेव प्रातिपदिकात् अनन्तरं तद्धित प्रत्ययं योजयामः दाशरथी इति अस्ति तत्र प्रातिपदिकस्य रूपं स्वीकृत्य वयं तद्धित प्रत्ययं योजयामः पुनः प्रातिपदिकमेव भवति न तु सुबन्तं दाशरथी दशरथस्य अपत्यं पुमान् दशरथ इति प्रत्यय दाशरथी इति भवति तदनन्तरं सुप्रत्ययं योजयामः चेत् दाशरथिः इति रूपं भवति दाशरथी इति प्रातिपदिकं तदनन्तरं दाशरथिः इति रूपं भवति तदिद प्रत्ययेषु अस्माकं पूर्वं किञ्चित् पठितम् इति चिन्तयामि प्रातिपदिकात् अनन्तरं योजयित्वा पुनः प्रातिपदिकम् एव सिद्ध्यति तदनन्तरं सुप्रत्ययं योजयामः सुबन्तं भवति एतावता किमपि क्लेशः अस्ति वा अवगतं खलु इदानीम् अद्य अस्माभिः पठितं किं महोदय किमपि प्रश्नः अस्ति वा अस्तु अद्य वयं सनादिप्रत्ययस्य विषये पठितवन्तः सनादिप्रत्ययाः 12 सन्ति तेषां योजनं कुत्र भवति इत्युक्ते प्रातिपदिकेभ्यः अपि भवति धातुभ्यः अपि भवति उभयोः भवति किन्तु उभयोः योजनानन्तरं धातुः एव भवति यदि प्रातिपदिकात् अनन्तरं सनादिप्रत्ययं योजयामः चेत् धातुः एव भवति धातोः अनन्तरं सनादिप्रत्ययं योजयामः चेत् पुनः धातुः एव भवति अवगतम् इदानीं पुत्र इति अस्ति पुत्रम् आत्मनः इच्छति इत्यस्मिन् अर्थे क्यच् इति सनादिप्रत्ययः पुत्र क्यच् पुत्रीय इति धातुः पुत्रीय once again we add the ting pratyaya it becomes putriyati अर्थः किं पुत्रम् आत्मनः इच्छति असूयति कण्डूयति दाशायते दाशः इव आचरति बहवः प्रत्ययाः सन्ति नामदातः इति उच्यन्ते येषां योजनं प्रातिपदिकेभ्यः भवति तेषां नामदातवः इति भवति पुनः तिङ् प्रत्ययस्य योजनेन क्रियापदम् असूयति दाशायते कण्डूयति इत्यादि रूपाणि भवन्ति तदनन्तरं धातोः अनन्तरं सन् इति एकः प्रत्ययः तस्य योजनं किं भवति धातोः अनन्तरम् एव भवति किं भवति पुनः पट् सन् पिपटिष इति भवति पिपटिष once again we add the ting pratyaya it becomes पिपटिषति इच्छार्थं बोधयितुं पिपटिषति इति रूपं सिद्ध्यति इदानीम् अवगतं वा so straight away they don't become subantam or tingantam प्रत्ययस्य योजनेन प्रातिपदिकं भवति अथवा धातुः भवति तदनन्तरं सुप्रत्ययस्य योजनेन सुबन्तं तिङ् प्रत्ययस्य योजनेन तिङन्तम् इति this is a broad like view of the pada how the prakriti pratyaya combination in Sanskrita. There are few more pratyayas like vikarana pratyaya stri pratyaya samasa api tadrisham eva bhavati samaseshu api kim bhavati padadvayam bhavati padadvayasya api vibhakti asti खलु इत्युक्ते सुप्रत्ययस्य लुक् इत्युक्ते लोपः भवति द्वयोः प्रातिपदिकयोः मेलनं भवति तदनन्तरं सुप्रत्ययं योजयामः चेत् सुबन्तं भवति सीतापतिः सीतायाः पतिः सीतायाः इत्युक्ते षष्ठी अस्ति खलु तस्य लोपः भवति सीता पतिः इत्यत्र प्रथमा एकवचनस्य लोपः भवति पथि सीता पथि तदनन्तरं पुनः सुप्रत्ययं योजयामः चेत् सीतापतिः सो सीतापति समासानन्तरं सीतापति इति प्रातिपदिकम् एव भवति पुनः सुप्रत्ययस्य योजनेन सीतापतिः इति भवति अस्य विषयः कोविदपाठ्यक्रमे न आवश्यकं किन्तु अस्य ज्ञानं बहु आवश्यकं अतः एव मया किञ्चित् इव उच्यते किमपि अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु
महोदय केवलं पुत्रीयति इति वदति किल पुत्रीयति इति अर्थः किम् इत्युक्ते पुत्रम् इच्छति इति वा आम् पुत्रम् आत्मनः इच्छति अन्येषां कृते नास्ति आत्मनः इच्छति इति अर्थः these pratyayas are so specific this taddita sanadi almost each and every pratyaya is very unique and they act only to that particular thing so putram atmanah ichchati putriyati tatra bahavah vedaah भिन्न भिन्न रीत्या सन्ति इदानीं just an overview we are getting just an overview of the different pratyayas वयं द्वित्वस्य विषये किञ्चित् पश्यामः किञ्चित् अधिकम् इव भासते चेत् वयम् अग्रिमवासरे अपि पुनः वदामि इदानीं वयं सन् विषये किं पठितवन्तः सनादि प्रत्ययेषु सर्वत्र द्वित्वं न भवति सन् प्रत्यये अन्यः एकः प्रत्ययः अस्ति यङ् इति तत्र एव द्वित्वं भवति सनादि प्रत्ययेषु इदानीं सन् प्रत्ययेषु अस्माभिः पठितम् इच्छार्थं बोधयति स इति अवशिष्यते केवलं धातोः अनन्तरम् एव युज्यते द्वित्वं भवति कदा द्वित्वं भवति इति किञ्चिदिव परिचयं प्राप्नुमः अत्र बहवः विषयाः सन्ति प्रक्रियां प्रविश्यामः चेत् बहु कठिनं भवति केवलं वयं किञ्चित् परिचयं प्राप्नुमः तदा एव रूपस्य अवगमनं किञ्चित् सुलभं भवति किमर्थं पिपट् चिकाद् बभू इत्यादि रूपं भवति इति वयम् अवगन्तुं शक्नुमः तदर्थं किञ्चित् परिचयम् अत्र उच्यते इदानीं धातुः किं पट् इति धातुः अत्र पट् प्रथमं द्वित्वस्य विषये प्रथमं किम् इत्युक्ते अत्र पट् इत्यत्र यः प्रथमः स्वरः प्रथमः व्यञ्जनम् उभयं स्वीकर्तव्यं पट् इत्यत्र पकारः अकारः ढकारः इति वर्णत्रयम् अस्ति पकारः अकारः ढकारः अत्र पकारः स्वर व्यञ्जनवर्णमस्ति अकारः स्वरः प्रथमः स्वरः प्रथमं व्यञ्जनम् उभयं वयं द्वित्वं करणीयम् उभयोः द्वित्वम् अस्माभिः करणीयं द्वित्वम् इत्युक्ते किं द्विवारं वक्तव्यम् अत्र पश्यन्तु पट् पकारः प्रथमं व्यञ्जनम् अकारः प्रथमः स्वरः सो प इस् रिपीटेड् ट्वैस् पट् अत्र पश्यन्तु खाद् अत्र खकारः व्यञ्जनम् आकारः स्वरः प्रथमः व्यञ्जनं प्रथमः स्वरः अतः किं भवति खा खाद् खाद् बिकम्स् खा खाद् द्वित्वानन्तरं भू अत्र भकारः ऊकारः सो उभयोः द्वित्वं भवति भू भू वन्द् अत्र वकारः अकारः उभयोः द्वित्वं वन्द् चिन्त् अत्र चकारः इकारः उभयोः द्वित्वं चिन्त् गम् अत्र गकारः अकारः उभयोः द्वित्वं गम् इदानीं ञा इत्युक्ते जकारः ञकारः उभयोः मेलनेन संयुक्ताक्षरं खलु अत्र प्रथम ञा इत्युक्ते जकारः ञकारः एकनिमिषम् स्क्रीन् दृश्यते खलु दृश्यते जा इत्युक्ते अत्र जकारः ञकारः कथं इत्युक्ते ज देन् चकारस्य पञ्चमः वर्णः अत्र अहं प्रदर्शयितुं न शक्नोमि च अवगच्छन्ति इति चिन्तयामि अत्र मिलित्वा एव रूपं प्रदर्शयति भिन्नरीत्या न प्रदर्शयति चकारः तदनन्तरं ञकारः पञ्चमः वर्णः च च झ झ ञ उभयोः झ ञ उभयोः मेलनानन्तरम् एव झ इति भवति सो अत्र प्रथमः झा इत्यत्र जकारः प्रथमं व्यञ्जनं
तदन् संयुक्त अक्षरम् अस्ति अतः किन्तु अस्माभिः प्रथमं व्यञ्जनं प्रथमं स्वरम् एव स्वीकर्तव्यम् अत्र जकारः एव प्रथमं व्यञ्जनम् आकारः स्वरः सो जा ञा इति रूपं भवति अवगतं वा संयुक्त अक्षरेषु अस्माभिः प्रथमं व्यञ्जनं किम् इति द्रष्टव्यं तस्य एव द्वित्वं भवति न तु द्वितीयस्य तदनन्तरं प्रथमं स्वरं स्वीकर्तव्यं जा झ इति भवति अत्र किमपि क्लेशः अस्ति वा प पठ खा खाद भु भू व वन्द् चि चिन्त् ग घं झा ञा जा ञा जिज्ञासा इत्यत्र अत्र किमपि क्लेशः अस्ति वा अस्तु प्रथमं सोपानम् एतत् अस्ति प्रथमस्य स्वरस्य प्रथमस्य व्यञ्जनस्य द्वित्वं भवति पठ बिकम्स् प पठ खाद बिकम्स् खा खाद इदानीं यदि प्रथमः स्वरः दीर्घः अस्ति अत्र पश्यन्तु आ प्रथमः स्वरः कः आकारः आकारः दीर्घः अस्ति चेत् तस्य ह्रस्वः भवति खा खाद बिकम्स् ख खाद द्वितीयं सोपानं किम् इत्युक्ते प्रथमस्य स्वरस्य प्रथमः स्वरः यदि दीर्घः अस्ति चेत् तस्य ह्रस्वः भवति खा खाद बिकम्स् कखाद अत्र किमपि भेदः नास्ति प इस् आल्रेडी अ ह्रस्व सो देयर इस् नो चेंज प पठ भू भू अत्र भू इति ऊकारः दीर्घः अतः भु भू इति भवति व वन्द् अत्रापि चि चिन्त् ग गम् जज् इत्र अत्र त्रिषु स्थलेषु अपि भेदः नास्ति अत्र जा अस्ति अतः ज इति भवति प्रथमस्य स्वरस्य ह्रस्वः भवति द्वितीयं सोपानम् एतद् भवति अत्र क्लेशः अस्ति वा प्रथमस्य स्वरस्य प्रथमस्य व्यञ्जनस्य द्वित्वं तदनन्तरं यदि स्वरः दीर्घः अस्ति तस्य ह्रस्वः भवति इदानीं तृतीयं सोपानं किम् इत्युक्ते प्रथमं व्यञ्जनम् अस्ति खलु यदि तद् महाप्राणः अस्ति चेत् अल्पप्राणः भवति उदाहरणार्थम् अत्र पश्यन्तु खा खाद् अत्र ख इति व्यञ्जनम् एषः महाप्राणः क ख इति महाप्राणः अतः अस्य अल्पप्राणत्वं भवति ख बिकम्स् क भू बिकम्स् भू भू व अत्र चेञ्ज् नास्ति अत्र अन्यत्र अत्र भेदः नास्ति अतः तादृशमेव तिष्ठति प्रथमं स्वरस्य व्यञ्जनस्य द्वित्वं स्वरस्य ह्रस्वं भवति व्यञ्जनस्य अल्पप्राणत्वं भवति अत्र किमपि क्लेशः अस्ति वा एतावन्ति सोपानानि सन्ति अत्र धातोः प्रक्रियार्थम् एतावता किमपि प्रश्नः नास्ति चेत् अहम् अग्रे वदिष्यामि इदानीं पश्यन्तु प्रथमः स्वरः अस्ति वर्णः अस्ति खलु अकारः अस्ति चेत् इट् बिकम्स् इकार प बिकम्स् पि क बिकम्स् की अकारः अस्ति चेदेव इकारः भवति अत्र उकारः अस्ति किमपि भेदः नास्ति भू एव तिष्ठति वकारः अस्ति चेत् वि अत्र इकारः अस्ति अतः भेदः नास्ति गकारः अस्ति इट् बिकम्स् गी जकारः अस्ति इट् बिकम्स् जी प्रथमं स्वरस्य व्यञ्जनस्य द्वित्वं स्वरस्य ह्रस्वत्वं व्यञ्जनस्य अल्पप्राणत्वम् अकारस्य इकारः भवति चतुर्थं सोपानम् एतद् भवति महोदय बुबु तत्र ह्रस्वं किल ह्रस्वः इत्युक्ते तद् स्वरस्य विषये एव भवति खलु तत्र अत्र अभवत् भू बिकम्स् फिफ्थ कॉलम अत्र वा कॉलम बुबु न 1 2 3 4 5 अत्र न तत् अत्र भू भू अत्र अकारः अस्ति चेतेव इकारः भवति अत्र उकारः एव अस्ति खलु उकारः परन्तु तत्र बुभु अस्ति तत् पश्चात् भू भू इति अस्ति किल तत् बुभु न the next column should be बुभु no दोषः इति मन्ये अत्र भू becomes boo boo yeah then next is boo boo then boo boo then the next one ओ आम् सत्यं अत्र दोषः अस्ति क्षम्यताम् अत्र दोषः अस्ति भू एव
धन्यवादाः महोदय। भू एव क्षम्यताम्। Bhu becomes duplicated bhu bhu, then bhu becomes hrasva bhu bhu, then this bhu also becomes alpa prana bhu bhu iti रूपम्। अत्र किमपि भेदः नास्ति। किमर्थम् इत्युक्ते अत्र अकारः नास्ति, उकारः एव अस्ति। भू भू इति एव भवति। इदानीम् अन्तिमं सोपानं भवति कुहोश्चुः इति चुत्वम् इति उच्यते। अस्मिन् विषये इदानीं बहु चिन्तनं न आवश्यकम्। इदानीं किं चिन्तयन्तु, ककारः अस्ति चेत् चकारः आदौ, ककारः अस्ति चेत् इट् बिकम्स् च, गकारः अस्ति चेत् झ, हकारः अस्ति चेत् ज। इदानीम् अत्र प अस्ति, अत्र किमपि भेदः नास्ति। अत्र किमस्ति, क अस्ति, क बिकम्स् च, सो किखाद् बिकम्स् चिखाद्। ओन्ली क, इफ् देर् इस् क इट् बिकम्स् च, ग अस्ति चेत् ज भवति, ह अस्ति चेत् अपि ज भवति। अत्र उदाहरणं पश्यतु, गिगिम् इत्यत्र ग बिकम्स् जि, जिगम्, जिगम् इति भवति। ह अस्ति चेत् इट् आल्सो बिकम्स् ज। These are the steps involved in Dvitvam. There are multiple steps ahead, but this is a basic. This is also why we are seeing a little on that, is because then only we'll get an idea of how the Rupa comes. In order to remember also, we need some logic, right? That's why we are trying to give this logic so that we can understand the Rupas. Kantastam api, kantastartam api kinchit logic avashyam khelu, tadartam eva dvitvasya parichayam eva etat vakshyamah. तत्र अन्ये बहवः विषयाः सन्ति। अत्र प्रथमः अच्वा, द्वितीयः अच्वा इत्यादि विषयेषु एव बहवः चर्चा गच्छन्ति। इदानीं स्वीकुर्वन्तु प्रथमः स्वरः, प्रथमः व्यञ्जनं। प्रथमं तस्य डुप्लिकेशन् द्वित्वं भवति। दीर्घः अस्ति चेत् ह्रस्वः भवति, महाप्राणः अस्ति चेत् अल्पप्राणः भवति, अकारः इकारः भवति, क वर्गः अस्ति चेत् च वर्गः भवति, हकारः अस्ति चेत् अपि ज भवति इति सामान्य नियमः द्वित्वस्य कृते। एतदेव वयम् अप्लै कुर्मः चेत् अत्र रूपाणि वयं किञ्चित् इव गेस् कर्तुं शक्नुमः। अत्र पश्यन्तु, रक्ष, अत्र र र र इति भवति। एकनिमिषम्, रक्ष इति धातु। प्रथमः स्वरः, प्रथमं व्यञ्जनं रेपः, प्रथमं स्वरः अकारः, सो र र इति भवति प्रथमम्। अत्र महाप्राणः वा अल्पप्राणः वा अथवा ह्रस्वः स्वरः इत्यादि भेदः नास्ति खलु। रकारः इति रेपः महाप्राणः नास्ति, अकारः दीर्घः नास्ति, अतः तादृशमेव तिष्ठति। Then the third, then the other step, a becomes e. ri raksh iti bhavati. Atra kakarasya chakara ityadi रूपम् अपि न भवति। So ri raksh iti रूपं भवति, तदनन्तरं ri rakshishati iti भवति। Generally this ksha also becomes e, but not everywhere. It depends upon the dhatu setva vetva iti tatrapi bahavaha vishayaha santi. Just to understand the Dvitvam, the first part of the Dvitvam, we did the intro part. So ri raksha iti bhavati. Di dhav, idanim dhavati swikurmah. Dhav iti asti. Pratamaha vyanjanam dhakaraha. Tadanataram akaraha asti. So kim bhavati? Dha, dhav iti bhavati. Then we are focusing only on the first dha. Dha iti mahapranaha. So it becomes alpa prana. And akara is dirgha, so it becomes rasva. Dha dhav iti bhavati. Then akara becomes ikara. Di dhav. Then dida vishati. This va also becomes e. Atra pashyantu dida vishati. Dida vishati. Tadrusham rupam gacchati. Kad, idanim kad swikurmah chet has swikurmah. Atra pashyantu ha has iti bhavati. Atra dirgham va mahapranam va kimapi bedaha nasti. So he has iti bhavati. Hakaraha ji bhavati. Then has. Ji has iti bhavati. Ji has ishati iti bhavati.
जिहसिष्यति इति रूपं भवति। एतादृशं वयं लट्लकारस्य रूपाणि ऊहितुं किञ्चिदिव ऊहितुं शक्नुमः। यदि लट्लकारस्य रूपं जानीमः तदनन्तरं तदनुसृत्य एव अप्रत्ययस्य अथवा ऊ प्रत्ययस्य योजनं कृत्वा वयम् ऊहितुं शक्नुमः। किन्तु अस्माभिः पुनः पुनः अभ्यासः करणीयः एव। अत्र रूपस्य कण्ठस्थार्थं किमपि अन्यः मार्गः नास्ति। कृपया पिपठिषति पठितुम् इच्छति, पिपठिषा पठितुम् इच्छा इति एकवारं उक्त्वा प्रयत्नं कुर्वन्तु गृहे अपि। अहमपि गृहकार्यं दास्यामि। अत्र किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु। अस्मिन् वर्गे एतत् अलं। वयम् अग्रे अस्मिन् समयः अपि अतीतः। अग्रे पुनः एकवारं पुनरावर्तनं कृत्वा किञ्चित् अभ्यासं कुर्मः। तदनन्तरं षत्वस्य विषये अपि किञ्चित् वदामि। किमपि इदानीं प्रश्नाः सन्ति चेत् पृच्छन्तु। ओ एवं वा? श्रुतं वा? So simple and so sweet. महोदय क्षम्यतां, मया न श्रुतम्। किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु। अहं पीपीटी शेर् करोमि, गृहकार्यमपि शेर् करोमि। महोदय धन्योऽस्मि। तत्र सम्पूर्णकवर्गस्य च वर्गः एव भवति वा? सम्पूर्णकवर्गस्य च वर्गः एव वा? उत्तमः प्रश्नः। किन्तु अत्र पश्यतु, एकनिमिषम्। अत्र सम्पूर्णकवर्गः अस्ति चेत् बिकास् आफ् दिस् अल्पप्राण इट् विल् एदर् बिकम्, इफ् इट् इस् क ख इट् विल् बिकम् क बिकास् आफ् अल्पप्राणत्वं खलु। If it is ga gha, it will become ga because of alpha pranatvam. So we will focus only on the first and the third. That is why first and the third is given here. Kuhos chuhu. Aham ekanimsham pradashayami. Idani pashyatu. So ka ka asti chetapi it becomes ka because of alpha prana it becomes ka. Ga ga asti chet ga bhavati. So ka becomes cha, ga becomes cha. Iti samanya ritya uchyate. अस्तु महोदय। Can you repeat the steps once again? द्वित्वं द्वित्वं वदामि। अत्र पश्यन्तु, द्वित्वस्य कृते बहवः अन्ये विषयाः सन्ति। एतत् परिचयम् एव इति चिन्तयन्तु मनसि, because don't get shocked if you come about different rules later. There are different rules. इदानीं पश्यन्तु, सामान्यरीत्या एतत् उच्यते पट् इति धातुः। तत्र प अ अकारः अकारः टकारः इति वर्णत्रयं। प्रथमं सोपानं किम् इत्युक्ते प्रथमस्य स्वरस्य प्रथमस्य व्यञ्जनस्य द्वित्वं भवति। यदा इत्युक्ते द्विवारम् उच्चारणं। प प पठ इति भवति, खा खा खाद् इति भवति। अत्र ककारः आकारः इति वर्णं द्वयोः द्वित्वं भवति। खा खाद् भू भू इति भवति। व अत्र भवन्द् चिचिन्त् इति रूपं भवति। एतदेव प्रथमं सोपानं। द्वितीयमस्ति, यदि द्वित्वानन्तरम् our focus is on the first, त्यजतु पट् इति त्यजतु. We are going to change whatever is happening on the first, not on the second pa. Whatever this hrasva and alpa prana, it is going to act on the first. Among the duplicated, we are going to focus only on the first duplicate, first letter. So pa pat, if it happens to be a mahaprana, it becomes alpa prana. If it happens to be a dirgha, it becomes rasva. Atra udaharanatam kha khad. Atra kha iti alpa pranaha, so it becomes ka. Kha iti dirgha, so it becomes ka. So it becomes kha khad, ka khad. Bu bhu, it becomes bu bhu, bu bhu. So both hrasva and alpa prana, they act on the first duplicated letter. Samyuktakshareshu avadhanena drashtavyam. Though samyuktaksharas has multiple vyanjana, we are going to focus only on the first vyanjana. So atra jakaraha eva pratamam vyanjanam. So jakarasya eva dvitvam bhavati. Atrapi doshaha ja iti bhavitavyam. धन्यवादः. तदनन्तरम् अकारः becomes इकार, पीपट् किकाद् बुभु इति भवति। अकारस्य विषये एव
तदनन्तरं ककारस्य चकारः गकारस्य चकारः इति भवति पिपठ चिखाद इत्यादि रूपाणि सिद्ध्यन्ते ओके अत्र दोष नास्ति जग्नाः बिकॉज आकारस्य हस्व भवति राइट कुत्र भगिनि हस्व लास्ट वन जाग्ना जग्ना सम्यक् अत्र इदानीं शुद्धम् अस्ति झा ञा झा अत्र ह्रस्वः नास्ति तत्र हस्व भवति राइट इदानीं शुद्धम् अस्ति शुद्धं कथं खा becomes kha so ja becomes ja ओ अत्र second hasva च च ज अत्र ज इति अल्प महाप्राण नास्ति खलु अत्र पश्यन्तु च च क्षम्यताम् च ज झ अत्र एतत् महाप्राणः अस्ति एतत् महाप्राणः अस्ति जकारः अल्पप्राणः एव we don't say jha then it becomes this I am talking in a hasva hrasva eva hrasva oh hrasva विषये एकनिमिषं hrasva विषये ja becomes ja आम् सत्यं या पूर्वं सम्यक् एव आसीत् मया एव दोषः कृतः इदानीम् आचरितः सम्यक् आसीत् पूर्वे आम् सम्यक् एव आसीत् अहं कुत्रापि दृष्ट्वा अहं भ्रमः जातः I think you saw in the first line that's why क्षम्यतां सम्यक् ja becomes ja and अत्र अल्पप्राणस्य विषये किमपि नास्ति ज झ then a becomes e then जिज्ञासते इति रूपं भवति your formula is perfect धन्यवादः महोदय मम प्रश्नः जेतुम् इच्छा इति अस्ति जेतुम् इच्छा तत्र किञ्चित् अपवादः वा तत्र जेतुम् इच्छा इत्यत्र नास्ति द्रष्टव्यम् अत्र जिज्ञासा विषये एव अपवादः अस्ति जेतुम् इच्छा एकनिमिषम् कुत्रापि परीक्षापत्रे मया दृष्टं तदर्थं पृच्छन् अस्मि एकनिमिषं पश्यामि अहमपि एतेषां विषये किञ्चित् रूपस्य स्मरणार्थं किञ्चित् क्लेशः भवति एव तत्र किञ्चित् विजिगिषति तादृशं बकारस्य उपस्थितिः अभवत् इति मया स्मरन् अस्मि जी जये खलु जी जये जयति सो सन्नन्तरूपाणि जिगीषति अत्र किमर्थम् अत्र गी भवति इत्यादि विषये सूत्राणि सन्ति अस्माभिः प्रक्रिया दृष्टा चेत् तत्र अत्र पश्यन्तु एतत् न आवश्यकं किन्तु किमर्थम् एतादृशं रूपाणि भवन्ति इत्युक्ते अत्र सूत्रमस्ति अत्र पश्यन्तु जी स जी जी इति द्वित्वम् आसीत् तदनन्तरम् अत्र पश्यन्तु जी बिकम्स् गी बिकास् आफ् दिस् सूत्र स्पेसिफिक् सूत्र विच इस् स्पेसिफिक् टु जे सन् लिटोर् जे इति एकं सूत्रमस्ति अतः एव जी बिकम्स् गी देर् आर् लाट् आफ् सच् अपवादास् संस्कृतभाषायाम् एतादृशं बहुत्र सन्ति एव इदानीं दा स्वीकरोतु तस्य रूपं भिन्नमेव भवति एतादृशं न भवति कुत्र अस्ति दा इत्यत्र दित्सति इति भवति पुस्तके अस्ति महोदय जेतुम् इच्छा इति जिगीषति इति एव रूपं केषाञ्चन विषये अस्माभिः कण्ठस्थमेव करणीयम् अत्र किमर्थम् इत्युक्ते सूत्रमस्ति तादृशम् अत्र पश्यन्तु सन् योर् तादृशं सूत्रमस्ति खलु अस्मिन् विषये मा गच्छन्तु इदानीं न आवश्यकं सन् प्रत्ययस्य विषये लिट् धातोः अनन्तरं जे इत्यस्य घी भवति इति एतत् सूत्रं वदति अतः एतादृशरूपपरिवर्तनम् आसीत् किन्तु एतत् स्पेसिफिक् इट् इस् स्पेसिफिक् ओन्ली टु दिस् जी धातु इट् इस् नाट् कामन् टु आल् एतादृशानां ये भिन्नरूपाणि प्राप्नुवन्ति तेषां विषये किञ्चित् अवधानम् आवश्यकम् इदानीं दा धातु एव स्वीकुर्वन्तु
पठति पठतः पठन्ति इति भवन्ति, किन्तु दा धातोः विषये रूपं भिन्नं भवति खलु, लट्लकार एव। तादृशं किञ्चित् वैशिष्ट्यरूपं विशिष्टरूपं शक्नोति इत्यादि किञ्चित् विशिष्टं रूपं भवति खलु, तादृशं सर्वत्र भवति एव। अत्र पश्यन्तु दित्सति इति भवति। अनन्तरं गृह् धातोः अपि किञ्चित् भिन्नं दृश्यते। आम् आम्, बहवः धातवः तादृशाः सन्ति एव, तेषां कण्ठस्थमेव मार्गः, अन्यत् मार्गः किमपि नास्ति। किमर्थम् इत्युक्ते तत्र धातुः अस्ति, प्रयोगं तादृशम् आसीत्, अनुसृत्य पाणिनिः अपि सूत्रं रचितवान् इति एव अस्माभिः अवगन्तव्यम्। एतत् सामान्यमेव, तद् अतः एव आदौ एव उच्यते। It is like this ditvam will help us to match only some 70-80% of dhatus. Rest we have to see to the prakriya, which is not necessary at this level, but we can try to remember or understand, that's all. अस्तु, किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु। अग्रिमवासरे वयं किञ्चित् इतोपि अभ्यासं कुर्मः। भवन्तः अपि एकवारं पुनः आवलिं दृष्ट्वा पुनः वदन्तु, पठितुम् इच्छति पिपठिष्यति, पठितुम् इच्छा गन्तुम् इच्छा इत्यादि रूपस्य पुनः वदन्तु, तदा दृढं भवति रूपाणि। वाक्यरचनमपि भवति, अंडर्स्टैंड भवति, तद् अग्रिमे वासरे वयं पश्यामः, किञ्चिदिव पश्यामः। वयं वक्तुं शक्नुमः, बालकाः पिपठिषन्ति, तादृशं वयं वाक्यरचनामपि कर्तुं शक्नुमः। बालकः पिपासया पश्यति, पिपठिषुं बालकं माता आहूतवती, तादृशं वयं वाक्यरचनामपि वयं कर्तुं शक्नुमः। Prashant Mohodaya said something sometime back. What did you say? I couldn't hear. किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु, नो चेत् वयं समापयामः। अस्तु, सुधा महोदय कृपया शान्तिमन्त्रं वदतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादाः। धन्यवादः। धन्यवादः। धन्यवादः महोदय।